सरस्वति नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम् श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करं शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। तृतीयं श्लोकं पठामः। न माता पिता वा न देवा न लोकाः न वेदा न यज्ञा न तीर्थं ब्रुवन्ति सुषुप्तौ निरस्तातिशून्यात्मकत्वात् तदेकोऽवशिष्टः शिवः केवलोऽहम्। सुषुप्तौ निरस्तातिशून्यात्मकत्वात् तत्र निरस्तातिशून्यात्मकत्वात् इत्यस्य एकं व्याख्यानम् अस्माभिर्विचारितम्। इदानीं तस्यैव अपरं व्याख्यानं पश्यामः। यद्वा निरस्तम् अशनायाद्यतीतम् अद्वितीयम् अतिशून्यं यद्ब्रह्म तदात्मकत्वात्। अस्मिन् द्वितीये व्याख्याने निरस्तम् इत्यस्य अर्थः अशनायाद्यतीतम् इति। अशनाया पिपासे शोकं मोहं जरा मृत्युमत्येति इति श्रुतेः अशनायाद्यतीतं संसारातीतम् इत्यर्थः। निरस्तम् इत्यनेन संसारातीतत्वं संसारविनिर्मुक्तत्वं ज्ञायते। अद्वितीयम् अतिशून्यम् अतिशून्यम् इत्यस्य अर्थः अद्वितीयम् इति, नाम द्वितीयशून्यम् इत्यर्थः। निरस्तं च तत् अतिशून्यं निरस्तातिशून्यम् इति कर्मधारयः। ब्रह्म निरतिशयम् अतिशून्यम् निरस्तातिशून्यम् निरतिशय निरस्तातिशून्यम् इत्युक्ते ब्रह्म। निरस्तातिशून्यं यद्ब्रह्म तदात्मकत्वात्। निरस्तातिशून्यम् आत्मा यस्य सः निरस्तातिशून्यात्मा तस्य भावः निरस्तातिशून्यात्मकत्वं तस्मात्
निरस्तातिशून्यात्मकत्वात् इति समासः। निरस्तातिशून्यात्मकत्वात् इति मम इत्यस्य विशेषणं। मम सुषुप्तौ निरस्तातिशून्यात्मकत्वात् नाम अहं सुषुप्तौ निरतिशयशून्यात्मको भवामि। नाम ब्रह्मणा सह सुषुप्तौ मम एकीभावो भवति, ब्रह्मणा सह मम अभेदो भवति इत्यभिप्रायः। तथा च श्रुतिः अस्मिन्नर्थे श्रुतिप्रमाणम् उपस्थाप्यते। यदा वै पुरुषः स्वपिति नाम सता सौम्य तदा संपन्नो भवति तद्यथा प्रियया स्त्रिया संपरिष्वक्तो न बाह्यं किंचन वेदनान्तरम् इति। यदा वै पुरुषः स्वपिति नाम, यदा पुरुषः स्वपिति नाम भवति, नाम यदा तं जनाः स्वपिति इति वदन्ति, इत्युक्ते यदा सः सुषुप्तिम् अनुभवति तदा सता सौम्य तदा संपन्नो भवति, तदा सः सता सदाख्येन ब्रह्मणा संपन्नो भवति, एकत्वापन्नो भवति। तद्यथा प्रियया स्त्रिया संपरिष्वक्तः न बाह्यं किंचन वेदनान्तरम्। यथा कश्चन पुमान् प्रियया स्त्रिया संपरिष्वक्तः बाह्यम् आन्तरं वा किंचित् न जानाति, बहिः यद्भवति तत्किमपि न जानाति, तथैव अयमपि जीवः यदा स्वपिति तदा स्वम् अपीतो भवति। स्वपिति इत्यस्य निर्वचनं छान्दोग्ये दृश्यते, स्वम् अपीतो भवति इति। नाम आत्मानम् अपिगतो भवति, आत्मनि लीनो भवति। तदा उपाधिभिः सह अस्य तादात्म्यं नास्ति। इति तेन जगत्कारणीभूत सर्वज्ञ सर्वशक्ति परिपूर्णानंद बोधरूपेण ब्रह्मणा सह एकत्वात् असंसारी एव जीवः इति सिद्धम्। तेन किं सिद्धं भवति इत्येतदुच्यते। यदा कश्चन सुषुप्तिम् अनुभवति तदा उपाधिसम्बन्धः नास्ति। यदा उपाधिसम्बन्धो नास्ति तदा तस्य संसारोऽपि नास्ति। तस्मात् उपाधिसम्बन्धकृतः एव जीवस्य संसारः। जीवस्य संसारित्वम् उपाधितादात्म्यकृतम् इत्येतदवगम्यते। इत्युक्ते स्वरूपतः जीवस्य संसारित्वं नास्ति, स्वरूपतो जीवः ब्रह्म एव इत्येतत् प्रतिपादितं भवति। जगत्कारणीभूत सर्वज्ञ सर्वशक्ति परिपूर्णानंद बोधरूपेण ब्रह्मणा सह एकत्वात् जीवस्य एतद्लक्षणेन
ब्रह्मणा सह एकत्वात् असंसारी एव जीवः जीवः वस्तुतः असंसारी एव इति सिद्धम्। एवं तृतीयस्य श्लोकस्य व्याख्यानं समाप्तम्। इदानीं चतुर्थस्य श्लोकस्य सम्बन्धः। एवं तावत् त्रिभिः श्लोकैः वादिविप्रतिपत्तिनिराकरणपूर्वकं त्वं पदार्थो निर्धारितः। एवं तावत् तावत् नाम प्रथमतः आदौ त्रिभिः श्लोकैः विप्रतिपत्तिनिराकरणपूर्वकं त्वं पदार्थो निर्धारितः। त्रिभिः श्लोकैः त्वं पदार्थः निर्धारितः। त्वं पदार्थः इत्युक्ते न केवलं त्वं पदस्य वाच्यार्थः। त्वं पदस्य वाच्यार्थनिर्णयस्य अपेक्षा नास्ति। तत्तु विचारं विनैव सिद्धं भवति। किन्तु त्वं पदस्य यः लक्ष्यार्थः नाम शोधितार्थः तादृशः अर्थः निर्धारितः त्रिभिः श्लोकैः। कथं निर्धारितः? वादिविप्रतिपत्तिनिराकरणपूर्वकं वादिनां याः विप्रतिपत्तयः आसन् ताः विप्रतिपत्तिः निराकृताः। तासां विप्रतिपत्तीनां निराकरणं कृत्वा त्वं पदार्थः निर्धारितः निर्णीतः। सम्प्रति तत्पदार्थः तथैव निर्धारणीयः। सम्प्रति इदानीं तत्पदार्थः नाम तत्पदस्य लक्ष्यार्थः तथैव निर्धारणीयः। तथैव इत्युक्ते वादिविप्रतिपत्तिनिरासपूर्वकम्। तत्र निराकार्यावादिविप्रतिपत्तयः प्रदर्श्यन्ते। तत्र आदौ निराकार्याः वादिविप्रतिपत्तयः नाम बहूनां वादिनां यानि मतानि सन्ति, विभिन्नानि मतानि सन्ति, तानि मतानि निराकार्याणि भवन्ति। तेषां मतानां वेदान्तविरुद्धत्वात् तानि मतानि निराकरणयोग्यानि भवन्ति। तादृशानि मतानि विप्रतिपत्तयः इदानीं प्रदर्श्यन्ते। इदानीं पूर्वपक्षः। ननु न ब्रह्मणा सह जीवस्य ऐक्यम् उपपद्यते। ननु ब्रह्मणा सह जीवस्य ऐक्यं न उपपद्यते। जीवब्रह्मणोः ऐक्यम् इति औपनिषदं मतं नोपपद्यते इत्यभिप्रायः। कुतो नोपपद्यते? तथा हि सच्छब्दवाच्यं जगत्कारणं ब्रह्म सदेव सौम्येदमग्र आसीत् इत्यादि वाक्ये न प्रतिपादितं। कः पाठः भवतां पुस्तके? वाक्ये न इति एकमेव पदं वा?
वाक्येन प्रतिपादितम् इत्यस्ति। अपरः नञ्वर्तते किम्? न। तथा हि सच्छब्दवाच्यं जगत्कारणं ब्रह्म सदेव सौम्येदमग्र आसीत् इत्यादि वाक्ये न प्रतिपादितम् इति न इति पृथक् कृत्वा पठनीयं भवति। सच्छब्दवाच्यं जगत्कारणं ब्रह्म, जगत्कारणं ब्रह्म वाक्ये न प्रतिपादितम्। कस्मिन् वाक्ये? सदेव सौम्येदमग्र आसीत् इति वाक्ये। सदेव सौम्येदमग्र आसीत् इति वाक्ये जगत्कारणं ब्रह्म प्रतिपादितं न, किंचित् अन्यदेव जगत्कारणत्वेन तत्र प्रतिपादितम् इत्यभिप्रायः। ब्रह्मणः अन्यदेव किंचित् तत्र प्रतिपादितम्। जगत्कारणञ्च प्रधानमचेतनम् इति सांख्याः, तत्रादौ सांख्यानां मतं प्रदर्श्यते। जगत्कारणञ्च प्रधानम् अचेतनम् इति सांख्याः। सांख्यानां मते ब्रह्म जगत्कारणं न भवति। तर्हि जगत्कारणं किम्? अचेतनं प्रधानं। प्रकृतिः इत्यपि प्रधानमेवोच्यते। त्रिगुणात्मकं त्रयाणां गुणानां साम्यावस्थाभूतं प्रधानं तत् अचेतनं भवति। तादृशम् अचेतनं प्रधानं नाम प्रकृतिः इत्यर्थः। प्रकृतिः इत्युक्ते सर्वैरवगम्यते। मूलप्रकृतिः इत्यपि तैरुच्यते। मूलप्रकृतिः प्रधानम् इत्युक्ते सत्वरजस्तमसां गुणानां साम्यावस्था। त्रयः अपि गुणाः तस्मिन् प्रधाने सन्ति, किन्तु गुणानां साम्यावस्थावशात् तत्र प्रकृतिः अव्याकृतरूपेण तिष्ठति। किन्तु यदा साम्यावस्था विचाल्यते तदा सृष्टिर्भवति। प्रधानादेव तन्मात्रादीनां महदहंकारादीनां सृष्टिर्भवति इति सांख्यानां मतम्। पशुपतिरेव जगत्कारणं स च चेतनोऽपि जीवात् भिन्नः स उपास्य एवेति पाशुपताः। इदानीं पाशुपतं मतम्। पाशुपतम् इति केचन शैवाः शैवानां मतम्। तेषां नये पशुपतिः एव जगत्कारणम्। पशुपतिः नाम ईश्वरः, सः जगत्कारणं भवति। स च चेतनः अपि जीवात् भिन्नः, सः चेतनः। सांख्यवत् जगत्कारणम् अचेतनम् इति पाशुपता न ब्रुवन्ति। जगत्कारणं चेतनं, किन्तु जीवात् भिन्नः। जीवाः अन्याः सन्ति। जीवेश्वरैकत्वं तैर्नाङ्गीक्रियते। सः उपास्यः एव, सः पशुपतिः जीवैः उपास्यः एव भवति। उपास्यः एव इत्युक्ते ज्ञेयो न भवति। ज्ञानेन तस्य प्राप्तिः इति यदस्माभिर्वेदान्तिभिरुच्यते तदेतैर्नाङ्गीक्रियते इति पाशुपताः।
इदानीं वैष्णवानां केषाञ्चित् दर्शनमुच्यते। तत्र वैष्णवेषु पाञ्चरात्राः इति सन्ति। पाञ्चरात्रदर्शनम् इत्युक्ते भागवतदर्शनं। मुख्यरूपेण भागवतम् एव प्रमाणत्वेन स्वीकुर्वन्ति। तेषां मतमुच्यते भगवान् वासुदेवः ईश्वरो जगत्कारणम्। भगवान् वासुदेवः सः ईश्वरः, स एव जगत्कारणम्। तस्मादुत्पद्यते संकर्षणाख्यो जीवः। तस्मात् आदौ प्रथमः जीवः उत्पद्यते, तस्य नाम संकर्षणः इति। संकर्षणाख्यो जीवः। अत्र व्याख्याने जीवः सर्वजीवाभिमानी इत्यस्ति। व्याख्याने मम संपर्कः नष्टसंपर्कोऽस्मि। पुनरागतम्। कञ्चित् कालं नष्टसंपर्कः आसम्। जीवः इत्युक्ते सर्वजीवाभिमानी इत्यर्थः। संकर्षणाख्यो जीवः। तस्मान् मनः प्रद्युम्नः। तस्मात् प्रद्युम्नः उद्भवति। प्रद्युम्नः मनः इत्युच्यते। मनः इत्युक्ते सर्वमनोभिमानी इत्यर्थः। सर्वमनोभिमानी प्रद्युम्नः संकर्षणादुद्भवति। ततो अहंकारो निरुद्धः। ततः प्रद्युम्नात् अहंकारः। अहंकारः इत्युक्ते सर्वाहंकाराभिमानी अनिरुद्धः उद्भवति। एवं वासुदेवः ईश्वरः, तस्मात् संकर्षणः, तस्मात् प्रद्युम्नः, तस्मात् अनिरुद्धः इत्येवं चत्वारः भवन्ति। एते चत्वारः एव चत्वारः व्यूहाः इत्युच्यन्ते तेषां मते। तस्मादेव विष्णोः किञ्चन नाम वर्तते चतुर्व्यूहः इति। चतुर्व्यूहश्चतुर्गतिः इति विष्णुसहस्रनामे वर्तते खलु। तत्र चतुर्व्यूहः इत्युक्ते एते चत्वारः। एते चत्वारः तस्य व्यूहाः। चत्वारः व्यूहाः यस्य सः चतुर्व्यूहः। तेन कार्यत्वाज्जीवस्य। एतेन किं ज्ञायते इत्युक्ते जीवस्य कार्यत्वं स्वीक्रियते तैः। कार्यत्वात् जीवस्य। कार्यत्वादित्युक्ते संकर्षणादयः वासुदेवस्य कार्याणि भवन्ति। तस्मात् तेन सह ब्रह्मणः वासुदेवस्य अत्यन्तभेदः। वासुदेवस्य ब्रह्मणः ईश्वरस्य संकर्षणादिभिः सह अत्यन्तं भेदो वर्तते। जीवैः सह ब्रह्मणः अत्यन्तं भेदो वर्तते। तस्य अभेदस्य अवसरः एव नास्ति इति पाञ्चरात्रिकाः। एवं पाञ्चरात्राः वदन्ति। पाञ्चरात्रिकाः वदन्ति। पाञ्चरात्रिकाः इति केचन वैष्णवाः, तेषां
इदं मतम्। परिणामिनित्यः सर्वज्ञो भिन्ना भिन्न इति जैनाः त्रिदण्डिनश्च। अन्ये केचन वादिनः सन्ति जैनाः त्रिदण्डिनश्च। वस्तुगत्या तयोः मतयोः अनेके भेदाः सन्ति, किन्तु अत्र केषुचिदंशेषु तेषां साम्यवशात् अत्र ते एकीकृत्य प्रदर्शिताः सन्ति। परिणामिनित्यः सर्वज्ञः ईश्वरः परमात्मा सर्वज्ञः इति तैः अभ्युपेयते, किन्तु सः सर्वज्ञः परिणामिनित्यः, तस्य परिणामः वर्तते, तस्य स्वरूपे परिणामः भवति, किन्तु नित्यः। न तु अस्मन्मते इव कूटस्थनित्यत्वम् ईश्वरस्य परमात्मनः। परिणामिनित्यः सर्वज्ञः सः भिन्ना भिन्नः। भिन्ना भिन्नः इत्युक्ते कदाचित् भिन्नः कदाचित् अभिन्नश्च। भिन्नोऽपि भवति अभिन्नोऽपि भवति। पूर्णरूपेण भिन्नोऽपि नास्ति, अत्यन्तं भिन्नोऽपि नास्ति, अत्यन्तम् अभिन्नोऽपि नास्ति इति जैनाः त्रिदण्डिनश्च। त्रिदण्डिनः इति अन्ये केचन वैष्णवाः, तेषामिदं मतम्। नास्ति सर्वज्ञत्वाद्युपेतं ब्रह्म आम्नायस्य क्रियार्थपरत्वेन तत्र तात्पर्याभावात्। इदानीं मीमांसकानां मतम्, कर्मठानां मतम्। पूर्वमीमांसकाः ते किं वदन्ति? सर्वज्ञत्वाद्युपेतं ब्रह्म नास्ति। सर्वज्ञत्वाद्युपेतं ब्रह्म ईश्वरः परमात्मा इति नास्त्येव। कुतः नास्ति? तत्र वेदान्तवाक्यानि प्रमाणानि सन्ति। सत्यं ज्ञानमनन्तं ब्रह्म इत्यादिकं वाक्यं तत्र इत्यादीनि वाक्यानि तत्र प्रमाणानि सन्ति। एवं चेत् आस्तिकैर्भवद्भिः वेदवाक्यं प्रमाणत्वेन स्वीकुर्वद्भिर्भवद्भिः कथं ब्रह्म अपन्नोतुं शक्यते? इति चेत् तत्र पूर्वमीमांसकाः वदन्ति सत्यं वेदान्तेषु ब्रह्म प्रतिपादकानि वाक्यानि सन्ति। सत्यं ज्ञानमनन्तं ब्रह्म इत्यादीनि वाक्यानि सन्ति, किन्तु तेषां वाक्यानां स्वार्थे प्रामाण्यं नास्ति इति मीमांसकानाम् अभिप्रायः। ब्रह्म अस्ति इत्यत्र वेदान्तवाक्यानां प्रामाण्यं नास्ति। कुतो नास्ति इति चेत् मीमांसकाः वदन्ति आम्नायस्य क्रियार्थपरत्वेन। आम्नायः इत्युक्ते वेदः। सर्वोऽपि वेदः क्रियार्थपरः, नाम क्रियायाः प्रतिपादने एव, कर्मणां प्रतिपादने एव वेदानां तात्पर्यं वर्तते।
तस्मात् तत्र तात्पर्याभावात्, तत्र इत्युक्ते ब्रह्मणि, अक्रियात्मके ब्रह्मणि वेदान्तानां तात्पर्यं नास्ति। तर्हि सत्यं ज्ञानमनन्तं ब्रह्म इत्यादीनां वाक्यानां का गतिः इति चेत्, किन्तु वाग्धेन्वादिवत् सर्वज्ञत्वादिदृष्ट्या जगत्कारणं परमाण्वादिजीवो वा उपास्य इति मीमांसकाः। सत्यं ज्ञानमनन्तं ब्रह्म इत्यादीनां वाक्यानां कः अभिप्रायः, का तेषां गतिः इति चेत्, तेषां प्रयोजनम् उपासनम् एव। सत्यं ज्ञानमनन्तं ब्रह्म इत्युक्ते वस्तुतः ब्रह्म इति कश्चन पदार्थः अस्ति इति तत्र तात्पर्यं नास्ति, किन्तु जगत्कारणं किञ्चित् अन्यदस्ति इति मीमांसकाः मन्वते। परमाण्वादि जगत्कारणम् अस्ति। यत्किञ्चित् जगत्कारणम् अस्ति, ब्रह्मदृष्ट्या तस्य उपासनं करणीयम् इति उपासनार्थं वेदान्तवाक्यैः ब्रह्म उच्यते। अथवा जीवो वा उपास्यः, जीवः एव ब्रह्मदृष्ट्या उपास्यः। अहं ब्रह्मास्मि इति उपासनम् अनुष्ठेयम्। तस्मात् उपासनार्थं ब्रह्मणः प्रतिपादनम् इति मीमांसकानां नयः। तत्र दृष्टान्तः अभिधीयते तैः वाग्धेन्वादिवत्। तत्र क्वचित् उपासनं वर्तते, उपासनप्रतिपादकानि वाक्यानि सन्ति। वाचं धेनुमुपासीत इति। वाचं धेनुम् उपासीत, वाचि धेनुदृष्टिः करणीया। वाचि नाम वागिन्द्रिये धेनुदृष्टिः करणीया। तत्र वस्तुगत्या वाचः धेनुत्वं नास्ति, तथापि वाचं धेनुः इति कल्पयित्वा तस्य उपासनं क्रियते। तथैव यद्यपि ब्रह्म इति कश्चन पदार्थः नास्ति, तथापि सर्वज्ञत्वादिदृष्ट्या, सर्वज्ञत्वादिविशिष्टत्वेन किञ्चित् अन्यत् विद्यमानं वस्तु, जगत्कारणं परमाण्वादि वा जीवो वा, तस्य ब्रह्मदृष्ट्या उपासनम् एव वेदान्तवाक्यैः प्रतिपाद्यते इति मीमांसकाः, एवं पूर्वमीमांसकाः प्रतिपादयन्ति। भाट्टाः प्राभाकराश्च। अस्ति नित्यज्ञानादिमान् ईश्वरः सर्वज्ञः पृथिव्यादिकार्यलिङ्गानुमितः स च जीवाद् भिन्न एवेति तार्किकाः। इदानीं तार्किकाणां मतमुच्यते। तार्किकाः इत्युक्ते नैयायिकाः वैशेषिकाश्च, गौतमाः काणादाश्च। तेषां मते नित्यज्ञानादिमान् ईश्वरः अस्ति। ईश्वरस्य
ज्ञानादयः गुणाः नित्याः भवन्ति। अस्माकं ज्ञानम् अनित्यं भवति, कदाचित् ज्ञानम् अस्ति कदाचित् ज्ञानं नास्ति, किन्तु ईश्वरस्य ज्ञानादिकं नित्यं भवति। ज्ञानम् इच्छा एतत् सर्वम् ईश्वरस्य नित्यं भवति। नित्यज्ञानेच्छा कृत्याश्रयः, ज्ञानम् इच्छा कृतिः एतत् सर्वम् ईश्वरस्य नित्यं भवति। नित्यज्ञानादिमान् ईश्वरः, सः ईश्वरः सर्वज्ञः। अयम् ईश्वरः अस्ति इति कथं ज्ञायते? वयं तु उपनिषदं प्रमाणं वदामः, किन्तु नैयायिकाः तथा न वदन्ति। ते वदन्ति ईश्वरः अस्ति इति अनुमानं करणीयम्, अनुमानम् एव तत्र प्रमाणम्। कीदृशम् अनुमानं? पृथिव्यादि कार्यलिंगानुमितः। पृथिव्यादि कार्याणि सन्ति, पृथिव्यादीनि कार्याणि सन्ति, एतानि कार्याणि दृष्ट्वा अस्माभिः अनुमानं कर्तुं शक्यते। पृथिव्यादिकं कर्तृजन्यं कार्यत्वात् घटवत् इति। पृथिव्यादिकं यद्यत् दृश्यते जगति तत्सर्वं कर्तृजन्यं, नाम तस्य जगतः पृथिव्यादीनां कश्चन कर्ता वर्तते। तत्र हेतुः कः? कार्यत्वात्। जगत् कर्तृजन्यं, पृथिव्यादि इति मास्तु, जगत् इत्येव स्वीक्रियताम्। जगत् कर्तृजन्यं, तत्र हेतुः कार्यत्वात्। दृष्टान्तः घटवत् इति। एवं कार्यं तत्र लिंगं भवति। लिंगम् इत्युक्ते हेतु। कार्यत्वादिति हेतु। कार्यलिंग अनुमितः। ईश्वरः, नाम ईश्वरः अस्ति इति अनुमानेन ज्ञायते। स च जीवात् भिन्नः एव। सः जीवः, सः ईश्वरः जीवात् भिन्नः एव। जीवः इत्युक्ते अन्यः आत्मा, जीवात्मा इत्युच्यते। तार्किकमते तु जीवात्मानः बहवः सन्ति, किन्तु एकः परमात्मा ईश्वरः अस्ति। जीवेश्वरयोः अत्यन्तं भेदः तार्किकैरभ्युपेयते। तस्मात् तार्किकाः द्वैतवादिनः, भेदवादिनः, क्षणिकः सर्वज्ञः इति सौगताः। सौगताः इत्युक्ते बौद्धाः, सुगतमतानुयायिनः। सुगतः इति बुद्धस्य नाम। सर्वज्ञः सुगतो बुद्धः इति अमरकोशे वर्तते। सुगतः इति बुद्धः, बुद्धस्य अनुयायिनः बौद्धाः सौगताः इत्युच्यन्ते। सौगतमते ईश्वरः क्षणिकः सर्वज्ञः। ईश्वरः सर्वज्ञः इति तैरुच्यते, किन्तु सः क्षणिकः। तत् कथम् इति ते एव प्रष्टव्याः।
इदानीं पातञ्जलमतं प्रदर्श्यते। क्लेशकर्म विपाकाशयैः अपरामृष्टः नित्यज्ञानरूपः प्रधानांश सत्वगुण प्रतिफलिततया सर्वज्ञः संसारी विलक्षणः एव इति पातञ्जलाः। पातञ्जलाः नाम योगिनः, पातञ्जलदर्शनानुयायिनः। तेषां मते ईश्वरः अस्ति। तत्र योगसूत्रं वर्तते, क्लेशकर्म विपाकाशयैरपरामृष्टः पुरुषविशेष ईश्वरः इति सूत्रं वर्तते। स पूर्वेषामपि गुरुः कालेनानवच्छेदात्। तेषां मते ईश्वरः कः इत्येतत् उच्यते। क्लेशकर्म विपाकाशयैः अपरामृष्टः। अत्र क्लेशाः पञ्च सन्ति। तदपि पातञ्जलसूत्रे एव अस्माभिः ज्ञातुं शक्यते। अविद्यास्मिता रागद्वेषाभिनिवेशाः क्लेशाः। अविद्या अस्मिता रागद्वेष अभिनिवेशाः एते पञ्च क्लेशाः इत्युच्यन्ते। कर्म इत्युक्ते धर्माधर्मौ पुण्यपापौ। विपाकः इत्युक्ते कर्मणः फलं विपाकः इत्युच्यते। सुखदुःखरूपं सुखदुःखादि विपाकः। आशयः इत्युक्ते वासना संस्कारः वासना आशयः इत्युच्यते। एतैः अपरामृष्टः नाम अस्पृष्टः ईश्वरस्य क्लेशादयः न सन्ति। जीवस्य एव क्लेशादयः सन्ति, ईश्वरस्य एते न सन्ति। तस्माद् ईश्वरः अपरामृष्टः, एतैः अस्पृष्टः। नित्यज्ञानरूपः। ईश्वरः नित्यज्ञानरूपः नाम नित्यचिद्रूपः। ईश्वरः नित्यचैतन्यरूपः। वस्तुगत्या तार्किकैः ईश्वरः चिद्रूपः इत्येतन्नावगम्यते। तेषां मते ईश्वरस्य ज्ञानम् इति कश्चन गुणः अस्ति इत्युच्यते। किन्तु पातञ्जलाः ईश्वरस्य स्वरूपम् एव चिद्रूपं चैतन्यम् इति पातञ्जलाः अङ्गीकुर्वन्ति। नैयायिकमते तार्किकमते ईश्वरः चैतन्यस्वरूपः इत्येतन्नोच्यते। ईश्वरः इति कश्चन द्रव्यविशेषः, आत्मा इति कश्चन द्रव्यविशेषः, किन्तु तस्मिन् ज्ञानम् इति कश्चन गुणः अस्ति इत्येव तैरुच्यते। इत्युक्ते ज्ञानस्य आत्मनश्च भेदः गुणगुणीभावः तैः स्वीक्रियते। गुणगुणीभावः। किन्तु पातञ्जलानां मते ईश्वरः चिद्रूपः इत्यङ्गीक्रियते। तस्मिन् अंशे तु पातञ्जलानाम् अस्माभिः सह साम्यं वर्तते। वयमपि आत्मानं चिद्रूपं स्वीकुर्मः, तेपि आत्मानं चिद्रूपं वदन्ति इति केषुचिदंशेषु
अस्माकं साम्यं दृश्यते, सामीप्यं दृश्यते। नित्यज्ञानरूपः यद्यपि ईश्वरः नित्यज्ञानरूपः, स्वतः ईश्वरस्य सर्वज्ञत्वं नास्ति। ईश्वरस्य सर्वज्ञत्वं कथं भवति इति चेत् प्रधानांश सत्त्वगुण प्रतिफलिततया सर्वज्ञः। प्रधानस्य तत्र तैरपि पातञ्जलैः अपि सांख्यवत् प्रधानम् इति जगत्कारणम् अङ्गीक्रियते। वस्तुगत्या पातञ्जलमते जगत्कारणं प्रधानम्, ईश्वरः न जगत्कारणम्। ईश्वरः सर्वज्ञः, किन्तु ईश्वरः जगत्कारणम् इति तु तैर्नोच्यते। ईश्वरः पूर्वेषां गुरुः, सः आदिगुरुः इति तैरुच्यते, किन्तु जगत्कारणम् इति तु तैः नोच्यते। प्रधानम् इति जगत्कारणं यथा सांख्यैः उक्तं तदेव पातञ्जलैः अपि अभ्युपेयते। वस्तुगत्या पातञ्जलानां सांख्यानां च भेदः कः इत्युक्ते सांख्यैः ईश्वरः नाङ्गीक्रियते, किन्तु पातञ्जलाः ईश्वरम् अभ्युपगच्छन्ति इत्येव तेषां मुख्यः भेदः। अन्यथा तयोः दर्शनयोः प्रायः सर्वेषु अंशेषु साम्यमेव दृश्यते। प्रधानांश सत्त्वगुण प्रतिफलिततया सर्वज्ञः। प्रधानस्य अंशभूतः यः सत्त्वगुणः अस्ति, तस्मिन् ईश्वरस्य चैतन्यं प्रतिफलति। तस्मात् ईश्वरः सर्वज्ञो भवति। नाम प्रधानांशभूत सत्त्वगुणेन सह सम्बन्धवशात् ईश्वरः सर्वज्ञो भवति इत्यभिप्रायः। स्वरूपेण एव ईश्वरः सर्वज्ञो नास्ति, किन्तु सत्त्वगुणेन सह सम्बन्धहेतोः ईश्वरः सर्वज्ञो भवति। संसारि विलक्षणः एव ईश्वरः। संसारि विलक्षणः नाम जीवात् अत्यन्तं भिन्नः इत्यभिप्रायः। इति पातञ्जलाः एवं पातञ्जलाः जगुः। अद्वितीय परमानंद एव ब्रह्म एवं पूर्वपक्षाः प्रदर्शिताः। इदानीं सिद्धान्तनयः प्रदर्श्यते। अद्वितीय परमानंद एव ब्रह्म, अद्वितीयः परमानन्दः। अद्वितीयः इत्युक्ते सजातीय विजातीय स्वगत भेद शून्यः परमानंद रूपः एव ब्रह्म। तच्च जीवस्य वास्तवं स्वरूपम्। इदं ब्रह्म एव जीवस्य वास्तवं स्वरूपम्। वस्तुतः जीवः ब्रह्मैव। ब्रह्मात् भिन्नः जीवः नास्ति। मायया च सर्वज्ञत्वादिविशिष्टं। मायया इदं ब्रह्म, मायया नाम मायाम् उपाधित्वेन गृहीत्वा इदं ब्रह्म सर्वज्ञत्वादिविशिष्टं भवति। मायावशात् ब्रह्म सर्वज्ञं सर्वशक्तिमत् च भवति। जगतः उपादानं निमित्तं च
इदमेव ब्रह्म मायोपहितं सत् जगतः निमित्तकारणं च भवति उपादानकारणं च भवति इति औपनिषदाः नाम वेदान्तिनः वयम् एवं वदामः। औपनिषदः इत्युक्ते उपनिषत् प्रमाणमात्र प्रधानाः वेदान्तिनः। वयं वेदान्तिनः उपनिषत् प्रमाणम् एव प्राधान्येन स्वीकुर्मः। किन्तु अन्ये दार्शनिकाः अन्ये वादिनः यद्यपि केचन उपनिषत् प्रमाणम् अङ्गीकुर्वन्ति तथापि प्राधान्येन नाङ्गीकुर्वन्ति। यथा तार्किकाः प्राधान्येन तु अनुमानम् एव प्रमाणत्वेन स्वीकुर्वन्ति। तार्किकाः सांख्याः एते सर्वेपि प्राधान्येन अनुमानम् एव शरणं गच्छन्ति। किन्तु वयं जानीमः नैषा तर्केण मतिरापनेया अणीयान् ह्यतर्क्यमणुप्रमाणात्। जगत्कारणं ब्रह्म प्रमाणान्तरैः अनवगम्यम् इत्यतः तत्र उपनिषद्वाक्यान्येव प्रमाणानि इति वयम् अवगच्छामः। तस्मादस्माभिः उपनिषत् एव प्राधान्येन प्रमाणत्वेन स्वीक्रियते। तस्मात् वयम् औपनिषदाः उपनिषत् प्रमाणं येषां ते औपनिषदाः। एवं वादिविप्रतिपत्तिभिः संदिग्धे तत्पदार्थे औपनिषदपक्षस्य परिशेषेण तन्निर्णयाय आह भगवान्। एवं वादिविप्रतिपत्तिभिः संदिग्धे वादिनां विप्रतिपत्तयः सन्ति। तस्मात् जनानां संदेहो भवति कः पक्षः साधीयान् कः पक्षः प्रामाणिकः इति जगत्कारणविषये जनानां संदेहो भवति। तत्पदार्थविषये जनानां संदेहो भवति। तत्पदार्थः इत्युक्ते जगत्कारणम्। वस्तुगत्या छान्दोग्ये तत्त्वमसीत्यत्र तत्पदेन जगत्कारणम् एव उक्तं भवति। तत् जगत्कारणं किम् इति जनानां संदेहो भवति। यदा ते वादिनां विप्रतिपत्तयः शृण्वन्ति तदा तेषां संदेहो जायते। किं कारणं स्यात्? प्रधानं वा अद्वितीयं ब्रह्म वा जीवभिन्नः ईश्वरः वा किं कारणं भवति इति जनानां संदेहः जायते। तदा औपनिषदपक्षस्य परिशेषेण तन्निर्णयाय, परिशेषेण इत्युक्ते इतरमतनिरासेन औपनिषदपक्षस्य निर्दुष्टत्वव्यवस्थापनेन इत्यर्थः। इतरमतनिरासपूर्वकम् औपनिषदमतम् एव निर्दुष्टम् इति प्रदर्श्य तन्निर्णयाय तत्पदार्थनिश्चयाय
भगवान् आह भगवान् भाष्यकारः आह चतुर्थं श्लोकम् आह चतुर्थं श्लोकं पठामः न सांख्यं न शैवं न तत्पाञ्चरात्रम् न जैनं न मीमांसकादेर्मतं वा विशिष्टानुभूत्या विशुद्धात्मकत्वात् तदेको वशिष्ठः शिवः केवलोऽहम्। सांख्यं शैवं तत्पाञ्चरात्रं जैनं मीमांसकादेः वा मतं न साधु। एतानि मतानि दुष्टानि भवन्ति, अप्रामाणिकानि भवन्ति। कुतः? विशिष्टानुभूत्या विशुद्धात्मकत्वात्। विशिष्टानुभूत्या तत्त्वमसीति वाक्यजन्यं यत् विशिष्टज्ञानं वर्तते, तेन किम् अवगम्यते? आत्मनः विशुद्धात्मकत्वम् अवगम्यते। विशुद्धात्मकत्वात् आत्मा विशुद्धात्मकः, ब्रह्म विशुद्धात्मकम् इत्यवगम्यते। विशुद्धात्मकम् इत्युक्ते अखण्डम्, भेदरहितम्, अद्वितीयम् ब्रह्म इत्यवगम्यते। तस्मात् अन्यानि मतानि न साधूनि। तदेको वशिष्ठः शिवः केवलोऽहम् इति तु उक्तार्थम्। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ।